श्रीरासे माहिते वाहिता यदायो श्रीरान्तरिक्षत्वो मान्ते देखे वेदान्ते रापान्ते रौ हरयाः कान्ते वनस्पतयः शान्तिरभिषवे देवाः शान्तिर्ब्रह्म शान्तिः सर्वतो शान्तिः शान्तिरेव शान्तिः कामदामिरे यदो यदा तमे हसे ततो नो अवयं कुरु सन्ना कुरु प्रजाभ्यो वयन्नः पशुभ्यः भवतु अथ नमस्काराः श्रीमन्महागणाधिपतये नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः वाणी हिरण्यगर्भाभ्यं नमः श्री शशिपुरन्दराभ्यं नमः श्री उमामहेश्वराभ्यं नमः श्री लक्ष्मीनारायणाभ्यं नमः माता पितृ गुरुचरणकमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्रह्मणेभ्यो नमः एतत् सर्वप्रधान देवता द्वारिकाधीशाय नमः